अथ प्रणयगीतं गोप्यौचुः म एवं विभोरति भवान् गदितुं नृशंसं सन्त्यज्य सर्वविषयान् तव पादमूलं भक्ता भजस्व दुर्वग्रहमात चास्मान् देवो यथादिपुरुषो भजते मुमुक्षुन् यत्पत्यपत्यसुहृदामनुरुत्तिरङ्ग स्त्रीणां स्वधर्म इति धर्मविधा त्वयोक्तम् अस्त्वेवमेतदुपदेशपदे त्वयीशे प्रेष्टो भवान् तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयिरतिं कुशला स्वात्मन् नित्यप्रिये पतिसुतादिभिरार्थिते किं तन्नः प्रसीद परमेश्वरमास्मचिन्त्या आशान्दृतां त्वयि चिरादरविन्दनेत्र चित्तं सुखेन भवतापहृतं गृहेषु यन्निर्विशत्युतकरावपि गृह्य कृत्ते पादौ पदन्नचलतस्तव पादमूलाद्यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वदरामृतपूरकेन हासावलोककलगीतजरुच्छयाग्निं नो चेद्वयं विरहजाग्निपयुक्तदेहा ध्यानेन याम पदयोः पदवीं सकेते यर्ह्यम्बुजाक्षतौ पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्म तत्प्रभृतिनान्यसमक्षमङ्गः स्थातुं त्वयाभिरमितावत पारयाम स्त्रीर्यत्पदाम्बुजरजश्चकमेतुलस्य लब्ध्वा विवक्ष्यसि पदं किल भृत्यजुष्टं यस्याः स्ववीक्षणकृतेऽन्यसुरप्रयासस्तद्वद्वयं च तव पादरजप्रपन्नः तन्न प्रसीद रुजिनार्दनतेऽङ्घ्रिमूलं प्राप्ता विसृज्य वसति स्वदुःवासनाशा त्वत्सुन्दरस्मितनिरीक्षणतीव्रकाम तप्तात्मनां पुरुषभूषणदेहि दास्यं विक्षालकावृतमुखं तव कुण्डलश्रीगण्डस्थलादरसुधं हसितावलोकं दत्ताभये च भुजदण्डयुगं विलोक्य वक्षे श्रियेकरमणैः च भवामदास्य कास्त्रङ्गते कलपदायतमूर्छितेन सम्मोहितार्यचरितान्नचले त्रिलोक्यां त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गोद्विजद्रुमृगापुलकान्यविवरं व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगोप्ता तन्नो निदेहि करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणाम् इति प्रणयगीतम्।